हरिः ओम श्री गुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaaya. श्रीमन्नारायणीयं दशकं 26 श्लोका 3 दुग्ध अम्भोधेः मध्यभाजित्रिकोटे दुग्धाम्भोधेर्मध्यभाजित्रिकोटे क्रीडनशैले यूथपः अयं वशाभिः यूथपोऽयं वशाभिः क्रीडनशैले यूथपोऽयं वशाभिः दुग्धाम्भोधेर्मध्यभाजित्रिकोटे क्रीडनशैले यूथपोऽयं वशाभिः दुग्धाम्भोधेर्मध्यभाजित्रिकोटे क्रीडनशैले यूथपोऽयं वशाभिः सर्वान् जन्तून् अत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र न नोत्कर्षलाभः त्वद्भक्तानां कुत्र नोत्कर्षलाभः सर्वान् जन्तून् अत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः दुग्धाम्भोधेर्मध्यभाजित्रिकोटे क्रीडनशैले यूथपोऽयं वशाभिः सर्वान् जन्तून् अत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः दुग्धाम्भोधेर्मध्यभाजित्रिकोटे क्रीडनशैले यूथपोऽयं वशाभिः सर्वान् जन्तून् अत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः दुग्धाम्भोधेर्मध्यभाजित्रिकूटे क्रीडनशैले यूथपोऽयं वशाभिः सर्वान् जन्तून् अत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः दुग्धाम्भोधेर्मध्यभाजित्रिकूटे क्रीडनशैले यूथपोऽयं वशाभिः सर्वान् जन्तून् अत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः।